त्रिशब्दानि सम्बोधयामि किमपि स्मरति त्रिशब्दानि अहं वदामि त्रिशब्दः कुतः भवति त्रिशब्दः श्वः श्वः अर्थः तेलुगु भाषे किं भवति श्वः అంటే నిన్న రేపు द्विशब्दाः ह्यः ह्यः अर्थं किं भवति पूर्वरविवारे अहं सम्बोधयामि किं ज्ञातुं ह्यः शब्दाः अर्थः किं तेलुगुभाषे ह्यः निन्न त्रीणि शब्दानि किं भवति आद्य त्रिशब्दानि अहं वदतु पूर्वरविवारे एकः श्वः वदतु सर्वमपि श्वः ह्यः आद्य त्रीणि शब्दानि पूर्वरविवासरे अहं वदतु उपशब्दः कलियुगे स्मरणं स्वल्पं भवति न भवति तदर्थं लेखनी पुस्तके लिखतीव स्वल्पं स्मर्तं तदर्थं रविवारकार्यक्रमे सर्वमपि लेखनीं पुस्तकाम् आनय सर्वमपि आनय आद्य पुस्तकलेखनीं कुतः भवति इत्युक्ते हस्तः उत्तिष्ठ लेखनं पुस्तकं भवति वा भवति सञ्चिकाः भवन्तः लिखतु न लिखतु स्मरणं स्वल्पम् आद्यः वाक्यः अपि अहं वदामि पूर्वरविवारे वाक्याः द्वे वाक्याः भवन्ति द्वे त्रीणि वाक्यानि कोऽपि स्मरति वा त्रीणि वाक्यानि रविवारे पूर्वरविवारे 500 सभ्याः आगच्छन्ति एकः अपि प्रश्नः उत्तरः वदतु सर्वं किमपि ओके आद्य वाक्याः वदतु किं सर्वं कुशलं भवति महत् जवाबः उत्तरः किं भवति महत् सन्तुष्टः द्विवाक्यः पुनः मिलामः आगन्ति वा गच्छति वा वदतु पुनः मिलामः आद्य खाद्यवस्तुः शब्दाः अहं सम्बोधितवान् खाद्यवस्तु पेयपदार्थः लिखतु सर्वमपि लेखनीं पुस्तकं भवति वा लिखतु खाद्यवस्तूनि एकः अन्नं संस्कृतभाषे ओदनं वदतु त्रिवादे वदतु ओदनं अन्नम् ओदनं
నెయ్యి, ఘృతం, మజ్జిగ, తక్రం, తక్రం, सर्वमपि तक्रं मातायाः अपि वदतु तक्रं पेरुगु दधि दधि पालु क्षीरं दुग्धं दुग्धं या क्षीरं द्विशब्दाः दुग्धं क्षीरं कूरा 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 शाकं व्यंजनं शाकं या व्यंजनं एकपदः प्रयोगं रोट्टे शाकं शाकं व्यंजनं चपाती रोटे रोटिका पप्पू सूपः सूपः सांबार क्वादितं दक्षिण भारते सूपः या क्वादितम् अधिकः खादति क्वादितं सूपः अधिकः न क्वादितः अधिकः सेवितम् उपदंसः ऊरगाय उपदंसः उपदंसः ऊरगाय पचड़ी उप्पु लवणं मिठाई मिष्टान्न वड्डिंचंडी परिवेष्टितं परिवेष्टितं आद्य प्रसाद समये सर्वमपि ये वाक्यानि एतानि वाक्यानि वदतु ओदनं परिवेष्टितं पर्याप्तं चालु स्वल्पं కొంచెం पर्याप्तं చాలు చాలు ఓకే పరివేష్టితం వడ్డించడం प्रसाद विनियोगं करोति वा प्रसाद सेवा करोति वा वदतु स्वीकरोतु ओदनं स्वीकरोतु मिष्टान्नं स्वीकरोतु वदतु जो खादतु प्रसादं सेवतु तो वदति पर्याप्तं स्वल्पं परिवेष्टितं वड्डिंचंడి ये तीन शब्दाः प्रयोगं करोति तो ये शब्दाः आद्य संबोधितम् एकवदने आप एकवादे सर्वं शब्दाः वदतु कोई लिखतु प्रथमशब्दः सुबोधनं प्रथमशब्दः किं ओदनम् ओदनमर्थं द्विशब्दः घृतं स्वार्थं किं भवति तदनन्तरं तक्रं तक्रमर्थं किम् तदनन्तरं दधि अर्थं किं तदनन्तरं क्षीरं पर्यायपदः दुग्धमपि प्रयोगः कूर शाकं या व्यञ्जनं तदनन्तरं
शुपः न वदतु शुपः सांबार सांबार क्वथितं क्वथितं उपदंसः पच्चड़ी ऊरगाय रोटिका रोटिका हम एकः न वदतु चारु सारः सारः चारु सारः लवणं मिठाई मिष्टान्नं వడ్డించడం వడ్డించండి పరివేషి సారీ నేను చెప్తాను పరివేషయి చాలు పర్యాప్తం స్వల్పం స్వల్పం దదాతు కొంచెం వేయండి స్వీకరోతు తీసుకోండి ये सर्वं शब्दः किं भवति खाद्यवस्तूनि वो विशेषसूचिका किं भवति खाद्यवस्तूनि लिखतु अग्रे खाद्यवस्तूनि इति विषयः भवति पर्याप्तम् ओके द्विवाक्यानि आद्यपि हम संबोधितां षट्वाक्यानि भवतः ग्रामाः मी ग्राम यदि अहं डैश ग्राम्यानां निवासमस्मि लिखतु भवतः ग्राम किम् अहं डैश कोट्टपेट ग्रामस्य निवासी अस्मि द्विवाक्यं त्रीणि कुतः आगच्छामि ఎక్కడి నుంచి వస్తున్నారు మీరు कुतः आगच्छत कुतः आगच्छति అనండి అందరూ ఎక్కడి నుంచి వస్తున్నారు ఆన్సర్ విద్యాలయతః ఆగచ్చామి అంటే విద్యాలయం నుంచి వస్తున్నారు गृहतः आगच्छामि ఇంకేమొచ్చింది ఇంకొంచెం చెప్పండి దేవాలయతः ఆగచ్చామి దేవాలయం నుంచి వస్తున్నాం ఇంకోటి కుతః నెక్స్ట్ కుత్ర గచ్చతి ఎక్కడికి వెళ్తున్నారు కుత్ర గచ్చతి ఎక్కడికి వెళ్తున్నారు దేవాలయం గచ్చామి కార్యాలయం గచ్చామి शाकाय आलयः गच्छामि కూరగాయల మార్కెట్ ओके तो ये षड वाक्याः आसक्ति भवति या सर्वं ये संस्कृतवार्तालाप आसक्ति भवति न आमा न समय व्यर्थं भवति वा आम् न समय व्यर्थं संस्कृतभाषा वार्ता न आम् धन्यवादः।